नमः सर्वेभ्यः सुसायञ्च। अद्य वेदान्ते तत्त्वमसीति महावाक्यार्थविचारं कुर्मः। सदानन्दस्य तत्त्वमसि इत्येतन् महावाक्यं यद्यपि आत्मब्रह्मणोरैक्यं प्रतिपादयति, वेदान्तविदः वदन्ति यत् अभिधया अस्य वाक्यस्य यथार्थबोध असम्भवात् लक्षणा अङ्गीक्रियते। अत्र जहदजहल्लक्षणया यथार्थः अवगम्यते। तद् त्वम् इत्येतयोः मध्ये विद्यमान परोक्षत्व अपरोक्षत्व विशिष्टांशौ परस्परविरुद्धौ परिहरन्ति इयं लक्षणा अखण्डचैतन्यांशञ्च परिगृह्णन्ति तयोः ऐक्यम् उपपादयति। सामानाधिकरण्यं च विशेषणविशेष्यता लक्ष्यलक्षणसम्बन्धः पदार्थप्रत्यगात्मनाम्। अत्र पञ्चदशीकारः ब्रूते। नास्य महावाक्यस्य अर्थः संसर्गः न च विशेषः अपि तु अखण्डैकरसचैतन्यमेव अस्ति। संसर्गो वा विशिष्टो वा वाक्यार्थो नात्र सम्भवः अखण्डैकरसत्वेन वाक्यार्थो विदुषां मतः। दार्शनिकाः अस्य सम्पूर्णवाक्यस्य व्याख्यामेव महावाक्यार्थस्य संज्ञा दीयते। तत्त्वमसि इदं वाक्यं साक्षात् अखण्डब्रह्मपदस्य विरुद्धार्थकत्वेन प्रतिपादनाभावो वर्तते। अत्र तत् एवं त्वम् इत्यस्य समानाधिकरणसम्बन्धः मन्यते। भिन्नार्थपदानाम् एक एव अर्थः बोधार्थसम्बन्धः समानाधिकरणं भवति इति तत्त्वमसीति वाक्यार्थविचारः। इदानीं ब्रह्मस्वरूपं पठामः। सर्वाणि दर्शनानि दुःखत्रयाभिघाताय शुद्धबुद्धमुक्तस्वभावं सच्चिदानन्दं ब्रह्म अशिश्रयन्। एतेषु वेदान्तदर्शनं तु ब्रह्मैव सत्यं मन्यते। तद्व्यतिरिक्तं यत् किञ्चिदपि विद्यते जगति अस्मिन् सर्वम् असत्स्वरूपम्। तज्जगतः सर्वस्वं ब्रह्मैव स्वीकरोति। तदेव जगतः चराचरस्य उपादानकारणं निमित्तकारणं च अस्ति। एतदेव परमात्मरूपेण विश्वस्य अखिलस्य मूले तिष्ठति। सम्पूर्णः अयं लोकः ब्रह्मण एव विवर्तः विद्यते। स एकः अद्वितीयश्च अस्ति। यतोहि तेन समं सजातीयः विजातीयः च अपरः न विद्यते। एकमेवाद्वितीयं सन्नामरूपविवर्जितं सृष्टेः पुराधुनाप्यस्य ताद्वत्त्वं तदितीर्यते। सः ज्योतिषां ज्योति एवम् अवाङ्मनसगोचरः। सः परमात्मा अद्वितीयः सर्वव्यापकः सर्वान्तर्यामी साक्षी चैतन्यस्वरूपः निर्गुणः चेति न तत्समः च अभ्यधिकश्च कश्चन। ब्रह्म तु सर्वथा ज्ञानात्मकम् अज्ञानरहितं चित्स्वरूपं सत्स्वरूपम् आनन्दात्मकं च। ब्रह्मैव परमात्मा। परमात्मा तु प्रकाशानामपि प्रकाशः तेजसामपि तेजः अस्ति। तस्यैव तेजसा निखिलं जगत् द्योतते। अज्ञादीनां का कथा सूर्यचन्द्रतारकादयः न तस्य प्रकाशने प्रभावः। सः एको विश्वरूप एव सर्वदेवमयश्च वर्तते।
अत्र सत्यं किम् असत्यं किम् इति विषये शङ्कराचार्यस्तु एवं लिखितवान् यत् रूपेण यत् निश्चितं तत् रूपं न व्यभिचरति तत् सत्यम्। सर्वं खलु इदं जगत् ब्रह्मणः विवर्तरूपम्। वेदान्तदर्शनानुसारं ब्रह्म निर्विकल्पं निरुपाधि निर्विकारं चेति उररीक्रियते। तद्ब्रह्म द्विविधं निर्गुणं सगुणं च। परमार्थदृष्ट्या सच्चिदानन्दस्वरूपं निर्गुणं ब्रह्म इति श्वेताश्वतरोपनिषदि उक्तं यत् तदेव ब्रह्म अग्नौ आदित्ये वायौ चन्द्रमसि सर्वपदार्थेषु अन्तर्हितम्। आत्मा ज्ञानं रूपं ज्ञाता च अस्ति। आत्मा आत्मानं जानाति। अस्मिन् वाक्ये कर्तृरूप आत्मा एवं कर्मरूप आत्मा एक एव अस्ति। आत्मा नित्यः अव्यक्तः कूटस्थः निष्क्रियः विद्यते। आत्मा एव ब्रह्म अस्ति। तत्त्वमसि इति सिद्धान्ते अस्य प्रतिपादनं कृतम्। जगतः सर्वे जीवाः तु ब्रह्म एव सन्ति। अज्ञानवशात् ते पृथग् रूपाः दृश्यन्ते। यथा एकमेव जलं विभिन्नेषु जलाशयेषु पात्रेषु च विविधनामरूपेण उपचर्यते तथैव जीवाः विविधशरीरेषु विनिपत्य विविधनामरूपाणि उररीकुर्वते। प्रलयकालेऽपि यदा सर्वं जगत् विनश्यति ब्रह्म पूर्ववत् तिष्ठति। ब्रह्मसूत्रस्य निर्माता कृष्णद्वैपायनः वर्तते। अथातो ब्रह्मजिज्ञासा इति शङ्कराचार्यमते अथ पदस्य अर्थः आनन्दर्यं वर्तते। इदं सूत्रं ब्रह्मजिज्ञासायाः प्रतिपादकं वर्तते। ब्रह्मैव परमात्मा। परमात्मा तु प्रकाशानामपि प्रकाशः तेजसामपि तेजः अस्ति। तस्यैव तेजसा निखिलं जगत् द्योतते। अज्ञादीनां का कथा सूर्यचन्द्रतारकादयो न तस्य प्रकाशने प्रभवः। सः एकः विश्वरूपः एव सर्वदेवमयश्च वर्तते। वेदान्तदर्शनं तु ब्रह्मैव सत्यं मन्यते। तद्व्यतिरिक्तं यत्किञ्चिदपि विद्यते जगत्यस्मिन् सर्वम् असत्स्वरूपम्। तज्जगतः सर्वस्वं ब्रह्मैव स्वीकरोति। तदेव जगतः चराचरस्य उपादानकारणं निमित्तकारणं च अस्ति। एतदेव परमात्मरूपेण विश्वस्य अखिलस्य मूले तिष्ठति। इदं ब्रह्म स्वशक्त्या मायया सह सृष्टिम् इमं विरचति। सर्वेषु प्राणिषु यच्चेतनत्वं दृश्यते तद्ब्रह्मण एव। सर्वं खल्विदं जगत् ब्रह्मणः विवर्तरूपम्। वेदान्तदर्शनानुसारं ब्रह्म निर्विकल्पं निरुपाधि निर्विकारं चेति उररीक्रियते। तद्ब्रह्म द्विविधं निर्गुणं सगुणं च। जगतः सर्वे जीवाः तु ब्रह्मैव सन्ति। अज्ञानवशात् ते पृथक् रूपाः दृश्यन्ते। यथा एकमेव जलं विभिन्नेषु जलाशयेषु पात्रेषु च विविधनामरूपेण उपचर्यते तथैव जीवाः विविधशरीरेषु विनिपत्य विविधनामरूपाणि उररीकुर्वते। प्रलयकालेऽपि यदा
प्रलयकालेऽपि यदा सर्वं जगत् विनश्यति ब्रह्म पूर्ववत् तिष्ठति। एकमेव ब्रह्म मायया अनेकानि रूपाणि धारयति। एक एव परमेश्वरः कूटस्थनित्यो नामधातुः अविद्यया मायाविव अनेकधा विभाव्यते। अतः वेदान्तदर्शनस्य इदं दृढं मतं यत् मुक्तिः ब्रह्मतत्त्वस्य ज्ञानेनैव समुपद्यते। उक्तमपि मुक्तिस्तु ब्रह्मतत्त्वस्य ज्ञानादेव न चान्यथा स्वप्रबोधं विना नैव स्वस्वप्नो हीयते यथा। इति वेदान्तदर्शने। ब्रह्मलक्षणम् असाधारणधर्मवचनं लक्षणं। लक्षणं द्विविधं। स्वरूपलक्षणं सद्व्यावर्तकं स्वरूपलक्षणं। यथा सत्यं ज्ञानमनन्तं ब्रह्म, विज्ञानमानन्दं ब्रह्म, सच्चिदानन्दं ब्रह्म इत्यादयः। तटस्थलक्षणं कादाचित्कत्वे सति व्यावर्तकं तटस्थलक्षणं। ब्रह्मसूत्रे ब्रह्मणः तटस्थलक्षणं जन्माद्यस्य यतः वर्तते। स्मृतिरूपः परत्र पूर्वदृष्टावभासः इति भाष्यवचनम्। अध्यासं केचित् अन्यत्र अन्यधर्म अध्यासः इति कथयन्ति। शास्त्रं योनिः प्रमाणं यस्मिन् तस्य भावः शास्त्रयोनित्वम्। तस्मात् शास्त्रयोनित्वात् शास्त्रादेव प्रमाणात् जगतः जन्मादिकारणं ब्रह्माधिगम्यते। अतः सिद्धं ब्रह्मणः शास्त्रप्रमाणकत्वम्। इति ब्रह्मस्वरूपमपि समाप्तं। धन्यवादः।